तस्मै नमः। ॐ नमो भगवते वासुदेवाय श्रीकृष्णाय वयं नमः। ॐ नमो भगवते वासुदेवाय। वयं सप्तदश अध्याये नव श्लोकान् पठितवन्तः। दशम श्लोकम् एव अधुना अस्माभिः पठनीयमस्ति। प्रथमं वयं श्लोकं पठामः, तदनन्तरम् अर्थविषये चिन्तयामः। यातयामं गतरसं पूतिपर्युषितं च यद् उच्छिष्टमपि चामेध्यं भोजनं तामसप्रियम्। यातयामं गतरसं पूतिपर्युषितं च यत् उच्छिष्टमपि चामेध्यं भोजनं तामसप्रियम्। इदानीं वयं गतश्लोके तद् पूर्वश्लोके अष्टम नवम श्लोकेषु अथवा सप्तम अष्टम नवम श्लोकेषु वयं पठितवन्तः सत्त्वगुणयुक्त आहारः, रजोगुणयुक्त आहारः, तमोगुणयुक्त आहारः। किमर्थं तादृशभोजनं करणीयम्? तेन अस्माकं स्वभावे कीदृशभेदः भवति? सप्तमश्लोके उक्तवन्तः आहारस्त्वपि सर्वस्य त्रिविधो भवति प्रिया यज्ञस्तपस्तथा दानं तेषां भेदमिमं शृणु। तस्य कथं भेदाः भवन्ति इति वदन्ति। आयुस्सत्त्वबलारोग्य सुखप्रीतिविवर्धनाः रस्या स्निग्धा स्थिरा हृद्या आहाराः सात्विका प्रियाः। सात्विक आहारः किमस्ति? आयुस्सत्त्वबलारोग्यसुखप्रीतिविवर्धनः। एतस्य सर्वस्यापि वर्धनं करोति। किम्? आयुः, सत्त्वं, बलं च इत्युक्ते आरोग्यं, सुखं, प्रीतिः। पश्यतु, आरोग्यसुखप्रीतिविवर्धनाः, आयुस्सत्त्वबलारोग्यसुखप्रीतया तासां विवर्धनाः। तद् कथं भवति? आयुस्सत्त्वबलारोग्यसुखप्रीतिविवर्धनाः सत्त्वगुणयुक्त आहाराः। ते च रस्या रसोपेता स्निग्धा स्नेहवन्तः स्थिराः। तद् चिरकाल देहे हृद्याः हृदयप्रियाः आहाराः सात्विकप्रियाः, सात्विकस्य इष्ट आहाराः भवन्ति। तद् किं किं वर्धयति? आयुः, अनन्तरं मनसः दृढता, बलम्, आरोग्यं, सुखं, प्रीति, एतस्य सर्वस्यापि वर्धनं करोति। तत् कथं वयम् अवगन्तुं शक्नुमः? रसपूर्ण आहाराः, स्निग्धगुणः, तैलस्य यः गुणः अस्ति सः, अथवा घृतगुणः देहे चिरकालं तत् तिष्ठति। अस्माकं मनसः अपि तद् हृद्यं भवति। तादृश आहारः एव सात्विक आहारः इति उक्तवन्तः। अनन्तरं रजोगुणयुक्त आहारविषये अपि उक्तम्। खट्वम्ललवणात्युष्णतीक्ष्णरूक्ष विदाहिनः आहारराजसस्येष्टा दुःखशोकामयप्रदाः। कथं भवति? कटु, अम्ल, लवण, तिक्त, एतत् सर्वम् अधिकं भवति। अधिकदाहः भवति।
मुखं शुष्कं भवति एतस्य स्वीकरणेन। किं किं वर्धयति? दुःखं, शोकं, रोग। एतत् सर्वम् एतस्य कारणेन, एतादृश आहारकारणेन वर्धनं भवति। तदेव राजसप्रकृतिः येषामस्ति तेषाम् इच्छा तत्र भवति। किमस्ति? कट्वम्ललवणात्युष्णतीक्ष्णरूक्षविदाहिन आहारा राजसस्येष्ठा दुःखशोकामयप्रदाः। इतः परम् एकमेव अस्ति, तामसिकम् आहारं कथं भवति? पुरातन आहारं तदेव प्रथमं वदति। यातयामं गतरसं पूतिपर्युषितं च यत् उच्छिष्टमपि चामेध्यं भोजनं तामसप्रियाम्। पश्यतु, श्लोकं पठितवन्तः, तस्य पदच्छेदः विशेषेण तत्र पदच्छेदः करणीयः किमपि नास्ति, सामान्यपदानि एव। यातयामं गतरसं पूतिः पर्युषितं। न दृष्टं महोदय। न दृश्यते वा? पुनः श्लोकः दृश्यते परन्तु पदच्छेदः न दृश्यते। दृश्यते वा? डौन्लोडिङ्ग् इदानीं दृश्यते, समीचीनं। सम्यक्। यातयामं गतरसं पूति उच्छिष्टम् अपि च अमेध्यं भोजनं तामसः प्रियम्। तस्य पदार्थः कथं भवति? यातयामम् इत्युक्ते पुरातन आहारः। एकयामं समाप्तम् इत्यर्थः। इत्युक्ते पुरातनम् अन्नम्। गतरसं रसरहितः आहारः। पूति गुणविनष्टं, तस्य गुणः गतः, तादृश आहारः। पर्युषितम् इत्युक्ते उत्तमपदार्थः नास्ति, असमीचीनपदार्थः तेन कृतं। च यत् उच्छिष्टम् इत्युक्ते अन्येन भुक्तं, तस्य अवशिष्टं यदस्ति तदेव उच्छिष्टम् इति वदति। अपि च अमेध्यम्, अशुद्धम् आहारम्। अपि तत् तामस, तमोगुणयुक्तानां प्रियम् इष्टं भोजनम्। एतत् सर्वं ये तमोगुणयुक्ताः सन्ति तेषाम् इष्टभोजनं भवति। किम् इत्युक्ते पुरातन आहारः, उच्छिष्ट आहारः, गतरसः आहारः, तस्य गुणः नष्टः भवति, तादृश आहारः, असमीचीनपदार्थैः निर्मित आहारः। एतत् सर्वं तमोगुणयुक्त आहाराः भवन्ति। ये तमोगुणयुक्ताः जनाः सन्ति ते तदिच्छन्ति। इत्युक्ते यत् भोजनं यातयामं गतरसं पूतिपर्युषितं च उच्छिष्टं च अमेध्यम् अपि तामसप्रियम्। तमोगुण आहारः एषः। सत्त्वगुणाहारविषये उक्तवन्तः, रजोगुणाहारविषये उक्तवन्तः, तमोगुणाहारविषये उक्तवन्तः। एकैकस्य कुत्र इच्छा भवति तस्य भोजनेन तस्य स्वभावे कीदृशपरिवर्तनं भवति इति अत्र इदानीम् उक्तवन्तः। सामान्यः अर्थः पुरातनं, रसरहितं, गुणहीनम्, असमीचीनपदार्थैः कृतम्, अन्येन भुक्तस्य अवशिष्टम्, अशुद्धम् इत्यादि आहाराः तामसानां प्रियं भवति।
तामसानां प्रियं कीदृश आहारेण भवति इति उक्तवन्तः। किं यातयामं गतरसं पूतिपर्युषितं च यत् उच्छिष्टमपि चामेध्यं भोजनं तामसप्रियम्। तस्य भाष्ये आचार्यैः एवम् उक्तमस्ति, यातयामम् इत्युक्ते मन्दपक्वं, मन्दं मन्दं मन्दमेव तद् पक्वं भवति, तादृशमेव यातयामम् इति वदति। इत्युक्ते यावत् तस्य पक्वं भवेत् तावत् पक्वं नास्ति इत्यर्थः। तदेव यातयामम् इत्यस्य अर्थः। निर्वीर्यस्य गतरसशब्देन उक्तत्वाद्, यद् गतरसम् इति तेन पदेन किम् उक्तमस्ति, निर्वीर्यं, वीर्यं नास्ति इति उक्तं। तस्य गतरसम् इति पदेन तस्य वीर्यं नष्टमभवत्, तादृश आहारः। पूति इत्युक्ते किञ्चित् दुर्गन्धः आगच्छति ततः, तादृश आहारः। पर्युषितम् इत्युक्ते पाकानन्तरम् एकरात्रि समाप्त, तादृश आहारः। उच्छिष्टम् अन्यैः भुक्तं ततः अवशिष्टं यदस्ति तद्। अमेध्यं यज्ञं कर्तुं न शक्यते तादृश वस्तूनि। एतादृश वस्तूनि, एतादृशानि वस्तूनि कस्य कृते प्रीतिकरं भवति? तामसप्रकृति यस्य अस्ति तस्य कृते इच्छापूर्णं भवति। भाष्ये भगवान् वदति, यातयामं मन्दपक्वं निर्वीर्यस्य गतरसशब्देन उक्तत्वात् गतरसं रसविमुक्तं रसवियुक्तं पूति दुर्गन्धि पर्युषितं च पक्वं सत् रात्र्यन्तरितं च यद् उच्छिष्टम् अपि भुक्तशिष्टमपि अमेध्यम् अयज्ञार्हं भोजनं ईदृशं तामसप्रियम् इति तेन उक्तम्। त्रिविध आहाराणां विषये अपि अत्र उक्तवन्तः। तस्य गुणविषये अग्रे वदति, अथ इदानीं यज्ञः त्रिविधः उच्यते। त्रिविध यज्ञानां विषये वदति। किमर्थम्? यद् यद् यज्ञ सम्बन्धितं नास्ति, यज्ञे उपयोगार्थं न शक्यते, तस्य उपयोगः न करणीयः इति उक्तम्। तस्मात् यज्ञविषये इदानीं बोधयति। किम् इति? अफलाकाङ्क्षिभिर्यज्ञो विधिदृष्टो य इज्यते इष्टव्यमे वेति मनः समाधाय स सात्विकः। सात्विकः कथं भवति? अफलाकाङ्क्षिभिर्यज्ञो विधिदृष्टो य युज्यते यष्टव्यमेवेति मनः समाधाय स सात्विकः। पुनः अभी पठामः। अफलाकाङ्क्षिभिर्यज्ञो विधिदृष्टो य युज्यते यष्टव्यमेवेति मनः समाधाय स सात्विकः। यज्ञ फले इच्छां विना विधिदृष्टो य युज्यते, विधि प्रकारेण यः यज्ञं करोति, इत्युक्ते यष्टव्यमेवेति मनः यज्ञं करणीयम्, एतत् मम अनुष्ठानमस्ति, तादृशबोधेन मनः एकाग्रं कृत्वा किं सः यजनं करोति तत्सर्वमपि सात्विकमेव अस्ति इति वदति।
यज्ञशिष्टं यद् भवति तद् सात्विकम् इति वक्तुमेव अत्र एतस्य श्लोकस्य चिन्तनमस्ति। अफलाकाङ्क्षिभिः यज्ञः विधिदृष्टः यः युज्यते। पदच्छेदः अफलाकाङ्क्षिभिः यज्ञः विधिदृष्टः यः युज्यते। यष्टव्यम् एव इति मनः। यष्टव्यमेवेति मनः। यष्टव्यम् एव इति मनः समाधाय सः सात्विकः। अफलाकाङ्क्षिभिः इत्युक्ते फलं न इच्छन्ति ते, फलाकाङ्क्षां विना, फलेच्छां विना, फल इच्छारहिताः यज्ञः, तादृशयज्ञः विधिदृष्टः, शास्त्रविधिना नियतं, शास्त्रे यदुक्तं तादृशरीत्या यज्ञानुष्ठानं कृत्वा अवशिष्टं यदस्ति तद् यः तादृशं युज्यते, तादृशं कः करोति। यष्टव्यं यज्ञम् इति यदस्ति तद् मम कर्तव्यम् इति विचिन्त्य एव इति मनः समाधाय, एवं दृढनिश्चयेन, एवं मनसः एकाग्रतां सम्पाद्य सः सात्विकः सत्त्वगुणयुक्तः भवति। इत्युक्ते यज्ञकरणं मम धर्मः एव इति विचिन्त्य अन्य फलेच्छां विना शास्त्रविधि अनुसृत्य यः यज्ञं करोति तादृश आहारः कीदृशः भवति? यज्ञशिष्ट आहारः सात्विकगुणयुक्ताः भवन्ति। अन्वयः कथं भवति? यः विधिदृष्टः यज्ञः यष्टव्यमेव इति मनः समाधाय अफलाकाङ्क्षिभिः युज्यते सः सात्विकः। सात्विकाहारः यज्ञशिष्टं यदस्ति तत्सर्वं सात्विकं भवति। यज्ञं कथं करोति सः? मम कर्तव्यं मम धर्मः इति विचिन्त्य सः करोति। तत् कथं? विधि अनुसृतं, शास्त्रविधि अनुसृतं सः करोति। तादृश आहारः कीदृशः भवति? सात्विकाहारः भवन्ति। तात्पर्यमस्ति यः यज्ञं शास्त्रविधि अनुसारं विना फलेच्छा कर्तव्यम् इति मनसा आचरति सः सात्विकगुणयुक्तः। यः यज्ञं करोति कीदृशरूपेण करोति? फलाकाङ्क्षां विना शास्त्रविधिमनुसृत्य यज्ञं कृत्वा यः भोजनं करोति, यज्ञानन्तरं यज्ञशिष्टं यद् स्वीकरोति तद् सात्विकमेव भवेत् इति वदति। भाष्ये भगवत्पादैः किमुक्तम्? अफलाकाङ्क्षिभिः अफलार्थिभिः यज्ञो विधिदृष्टः शास्त्र चोदनादृष्टो यो यज्ञः युज्यते निर्वर्त्यते। यष्टव्यमेव इति यज्ञस्वरूप निर्वर्तनम् एव कार्यम् इति मनः समाधाय न अनेन पुरुषार्थो मम कर्तव्य इति एवं निश्चित्य सः सात्विको यज्ञ उच्यते। तस्यैव सात्विकयज्ञः इति वदति। इत्युक्ते फलाकाङ्क्षां विना आग्रहः नास्ति इति कारणेन विधिमनुसृत्य शास्त्रविधिमनुसृत्य यष्टव्यम् इति इत्युक्ते निश्चितरूपेण एतस्य यज्ञस्य निर्वहणं मया करणीयम् इति तावदेव मनसि विचिन्त्य
एतेन अन्यत् किमपि प्राप्तव्यम् इति नास्ति, पुरुषार्थस्यापि विषये चिन्तनं न करणीयम् इति विचिन्त्य मनसि एवं निश्चयं कृत्वा कः यज्ञनिर्वहणं करोति तादृशयज्ञमेव सात्विकयज्ञम् इति वदति। विधिमनुसृत्य फलाकाङ्क्षां विना सः मनः एकाग्रं कृत्वा यज्ञानुष्ठानं करोति चेत् तस्य यज्ञस्य नाम एव अस्ति सात्विकयज्ञः इति भवति। सात्विकरीत्या कथं यज्ञः करणीयः इति उक्तम्। अनन्तरम् अभिसन्धायतु बलं दम्भार्थम् अपि चैव यत् युज्यते भरतश्रेष्ठ तं यज्ञं विद्धि राजसम्। पूर्वं कथम् अस्माभिः स्वीकरणीयम् इति उक्तवन्तः, इदानीं कथं त्यक्तव्यं, कथं यज्ञ आचरणं करणीयम् इति वदति। सात्विकयज्ञम् इत्युक्ते किं? धर्मबुद्ध्या एतत् मम कर्तव्यम् इति विचिन्त्य फलाकाङ्क्षां विना शास्त्रानुसृतं किं कार्यं करोति तादृशयज्ञमेव सात्विकयज्ञः इति वदति। रजोगुणयज्ञः विषये अग्रिमश्लोके वदति, अभिसन्धायतु फलं दम्भार्थमपि चैव यत् युज्यते भरतश्रेष्ठ तं यज्ञं विद्धि राजसम्। कथं भवति? फल उद्देशं कृत्वा स्वस्य औद्धत्यप्रदर्शनार्थं कः यज्ञानुष्ठानं करोति? हे अर्जुन, तत् कीदृशयज्ञं भवति? राजसयज्ञम् इति वदति, रजोगुणयुक्तयज्ञम् इति वदति। पश्यतु, अभिसन्धाय तु फलं दम्भार्थम् अपि च एव यत् युज्यते भरतश्रेष्ठ तं यज्ञं विद्धि राजसम्। तत् किं वदति? राजसयज्ञम् इति वदति। अभिसन्धाय इत्युक्ते कः अर्थः? प्राप्तव्यम् इति इच्छया, किमपि प्राप्तव्यम् इति इच्छया एव करोति सः। फलं किं प्राप्तव्यं? यज्ञस्य फलं प्राप्तव्यम् इति इच्छया दम्भार्थं, समाजे प्रदर्शनार्थं, स्वस्य अहङ्कारस्य प्रदर्शनार्थं तादृश इच्छया यः युज्यते, यः यज्ञं करोति, हे भरतश्रेष्ठ, हे अर्जुन, तं यज्ञं, तादृशयज्ञं विद्धि, भवान् अवगच्छतु, अभिजानीहि। राजसं, तद् रजोगुणयुक्तं यज्ञमस्ति। समोगुण इदानीं सत्त्वगुणयज्ञं किमस्ति? धर्मार्थमेव फलाकाङ्क्षां विना शास्त्रविधिमनुसृत्य या यज्ञं करोति तत् सत्त्वगुणयुक्तमस्ति। दम्भार्थं, स्वस्य अहङ्कारप्रदर्शनार्थं फलेच्छासहितं यः यज्ञ अनुष्ठानं करोति तत् कीदृशयज्ञं भवति? तद् राजसयज्ञं भवति, रजोगुणयुक्तं भवति। अन्वयः तु भरतश्रेष्ठ दम्भार्थमेव फलम् अपि अभिसन्धाय यत् युज्यते तं यज्ञं राजसं विद्धि। रजोगुणयुक्तमपि उक्तम्। हे अर्जुन, अर्जुनं वदति, यत् यज्ञम् अहङ्कारार्थं तथा समाजे प्रदर्शनार्थं क्रियते तद् यज्ञं रजोगुणयुक्तम् इति विद्धि। सत्त्वगुणयुक्तम् उक्तम्, इदानीं रजोगुणयुक्तमपि उक्तवन्तः। स्वाभाविकतया अग्रिमं किं भवति? तमोगुणयुक्तम् अपि वदेत्।
पश्यामः अग्रिमश्लोकं पश्यामः किं भवति विधिहीनमसृष्टान्नं मन्त्रहीनमदक्षिणम् श्रद्धा विरहितं यज्ञं तामसं परिचक्षते पश्यतु विधिहीनमसृष्टान्नं मन्त्रहीनमदक्षिणम् श्रद्धाविरहितं यज्ञं तामसं परिचक्षते विधिहीनमसृष्टान्नं विधिप्रकारेण नास्ति अनन्तरम् अन्नदानादि कार्याणि नास्ति मन्त्रहीनमदक्षिणम् मन्त्रविहीनमस्ति दक्षिणादानमपि नास्ति श्रद्धाविरहितं यज्ञं श्रद्धां विना तामसं परिचक्षते तादृशयज्ञमेव तामसयज्ञम् इति वदति तमोगुणयुक्तम् अपि वदति किम् अस्ति पदच्छेदः विधिविहीनम् असृष्टान्नं मन्त्रहीनम् अदक्षिणम् श्रद्धाविरहितं यज्ञं तामसं परिचक्षते तमोगुणयज्ञं किमस्ति इत्येव अत्र विवरणं करोति विधिविहीनं विधि इत्युक्ते शास्त्रविधि शास्त्रविधिरहितम् असृष्टान्नम् इत्युक्ते यस्य कस्यापि कृते अन्नदानमपि न करोति तादृशम् मन्त्रहीनं मन्त्रविहीनं मन्त्ररहितम् अदक्षिणं दक्षिणारहितं दक्षिणामपि न ददाति दक्षिण नकारमस्ति तत् श्रद्धाविरहितं श्रद्धां विना एकाग्रतां विना यज्ञं तादृशरीत्या यज्ञानुष्ठानं करोति चेत् तामसं तमोगुणयुक्तं परिचक्षते एवं तत्र एव कथ्यते एवं तद् तमोगुणयुक्तयज्ञम् इत्येव वदति किमस्ति अफलाकाङ्क्षिभिर्यज्ञो विधिदृष्टो य युज्यते यष्टव्यमेवेदि मनः समाधाय स सात्विकः सात्विकं यदुक्तं तस्य साक्षात् विपरीतम् अत्र उक्तं किम् तत्र विधि अनुसृतम् इति उक्तम् अत्र किम् उक्तं विधिविहीनमसृष्टान्नं मन्त्रहीनमदक्षिणम् श्रद्धाविरहितं यज्ञं तामसं परिचक्षते एतस्य अन्वयः विधिविहीनम् असृष्टान्नं मन्त्रहीनम् अदक्षिणं श्रद्धाविरहितं यज्ञं तामसं परिचक्षते तात्पर्यं किमस्ति यदि यज्ञं शास्त्रविरहितं भवति मन्त्रविरहितं भवति दक्षिणारहितं भवति श्रद्धाहीनं च भवति तद् यज्ञं तमोगुणयुक्तम् इति जानीहि किं किम् इति वदति शास्त्रविधिम् अनुसृत्य नास्ति मन्त्रसहितं नास्ति दक्षिणारहितमेव श्रद्धाहीनः श्रद्धाविहीनं कीदृशः भवति तादृशयज्ञं किम् इति वदति तादृशयज्ञस्य नाम एव तामसिकयज्ञम् इति अत्र उक्तम् इदानीं त्रिविधयज्ञानामपि विषये उक्तवन्तः त्रिविधाहाराणां विषये पूर्वम् उक्तम् अनन्तरं त्रिविधयज्ञानां विषये उक्तम् त्रिविधाहारः आहारस्त्वपि सर्वस्य त्रिविधो भवति प्रिय यज्ञस्तपस्तथा दानं तेषां भेदमिमं शृणु आयुस्सत्त्वबलारोग्यसुखप्रीतिविवर्धनाः रस्याः स्निग्धा स्थिरा हृद्या आहारः सात्विकप्रियाः
കട്വം ലലവണാത്യുഷ്ണതീക്ഷ്ണരൂക്ഷവിദാഹിനഃ ആഹാരാ രാജസസ്യേഷ്ടാ ദുഃഖശോകാമയപ്രദാ യാതയാമം ഗതരസം പൂതിപര്യുഷിതം ച യത് ഉച്ഛിഷ്ടമപി ചാമേദ്യം ഭോജനം താമസപ്രിയം. ഇതഃ പരം ത്രിവിധയജ്ഞാനാം വിഷയെ വദതി. അഫലാകാംക്ഷിഭിർയജ്ഞോ വിധിദൃഷ്ടോ യയുജ്യതേ യഷ്ടവ്യമേവേതി മനഃ സമാധായ സ സാത്വികഃ. അഭിസന്ധായ തു ഫലം ദംഭാർത്ഥമപി ചൈവ യത് യുജ്യതേ ഭരതശ്രേഷ്ഠ തം യജ്ഞം വിദ്ധി രാജസം. വിധിഹീനമസൃഷ്ടാന്നം മന്ത്രഹീനമദക്ഷിണം ശ്രദ്ധാവിരഹിതം യജ്ഞം താമസം പരിചക്ഷതേ. സർവവിധ യജ്ഞാനാം വിഷയെ അപി ഉക്തം. അനന്തര ശ്ലോകെ കിം വദതി? महोदय भाष्यं नाम ഭാഷ്യം ഏതസ്യ വിധിവിഹീനം തസ്യ പശ്യാമः. വിധിവിഹീനം വിധിഹീനം യഥാചോദിതം ഇത്യുക്തെ തസ്യ വിപരീതം വിധി വിപരീതം ഇതി അസ്ത. വിധിഹീനം ഇത്യുക്തെ യഥാചോദിത വിപരീതം. യഥാ വിധി അസ്തി തസ്യ വിപരീതരീത്യ. അസൃഷ്ടാന്നം ഇത്യുക്തെ അന്നദാനം വിനാ ബ്രാഹ്മണേഭ്യോ ന സൃഷ്ടം ന ദത്തം ഇത്യുക്തെ അന്നദാനം വിനാ. അന്നം യസ്മിൻ യജ്ഞേ സ അസൃഷ്ടാന്നഃ ഇത്യുക്തെ അസൃഷ്ടാന്നം ഇത്യുക്തെ അർത്ഥ ബ്രാഹ്മണേഭ്യോ ന സൃഷ്ടം. ബ്രാഹ്മണാനാം കൃതേ ബ്രഹ്മജ്ഞാനിനഃ സന്തി തേഷാം കൃതേ ന ദത്തം അന്നം യേ യജ്ഞേ ഉപയോഗം കുർവന്തി തസ്യ നാമേവ അസൃഷ്ടാന്നഃ. തം അസൃഷ്ടാന്നം. അനന്തരം മന്ത്രഹീനം മന്ത്രതഃ സ്വരതഃ വർണ്ണതഃ ച വിയുക്തം സ്വരവിഹീന ശബ്ദൈഃ അഥവാ വർണ്ണവിഹീന ശബ്ദൈഃ തദേവ മന്ത്രഹീനം ഇതി വദതി. അദക്ഷിണം ഉക്തദക്ഷിണാരഹിതം ദക്ഷിണാം വിന ശ്രദ്ധാവിരഹിതം യജ്ഞം താദൃശം ശ്രദ്ധാം അപി വിന യജ്ഞാചരണം കരോതി ചേത് താമസം പരിചക്ഷതേ. തസ്യ നാമേവ താമസയജ്ഞഃ. തമോ നിർവൃത്തം ഇതി കഥയതി. തത് വിധിഹീനം ഇത്യുക്തെ കഥം വേദ വിധി അസ്തി തദനുസൃതം തസ്യ വിപരീതം കരോതി വിധിവിഹീനം ഇതി വദതി. അസൃഷ്ടാന്നം അന്ന ദാനം കരണീയം. തസ്മിन् ദിനേ യത് അന്നം നിർമ്മിതം തത് ദാനം കരണീയം. തത് വിനാ തസ്യ ഉപയോഗം കരോതി അസൃഷ്ടാന്നസ്യ ഉപയോഗം കരോതി. താദൃശയജ്ഞമേവ അസൃഷ്ടാന്നൈഃ യജ്ഞഃ ക്രിയത്തെ ചേത് തദപി കീദൃശയജ്ഞം ഭവതി ഇതി വദതി. അനന്തരമപി മന്ത്രഹീനമസ്തി മന്ത്രകഥനം വിന അഥവാ സ്വരവർണയോः ചിന്തനം വിന തത്ര ദോഷയുക്തം യഃ യജ്ഞം കരോതി തദപി മന്ത്രഹീനം ഇതി വദതി. അദക്ഷിണം ദക്ഷിണാം വിന ഏവം സർവം വിരഹിതഃ അശ്രദ്ധയാ യജ്ഞം കരോതി ചേത് താമസയജ്ഞം ഇതി വദതി. ഇതഃ പരം ത്രിവിധ തപഃ വദതി. ഇദാനീം ത്രിവിധ ആഹാരവിഷയുക്തം ത്രിവിധ യജ്ഞവിഷയുക്തം. തദനന്തരം ത്രിവിധ ആഹാരവിഷയെ വദതി. അത്ര കിം അസ്തി? ദേവദ്വിജഗുരുപ്രാജ്ഞപൂജനം ശൗചമാർജനം ബ്രഹ്മചര്യമഹിംസാ ച ശരീരം തപ ഉച്യതേ. പ്രഥമ തപഃ അസ്തി. കിമസ്തി പ്രഥമ തപഃ? ദേവദ്വിജ ഗുരുപ്രാജ്ഞപൂജനം ശൗചമാർജനം ബ്രഹ്മചര്യമഹിംസാ ച ശരീരം തപ ഉച്യതേ.
पदच्छेदः देवद्विजगुरुप्राज्ञपूजा तेषां सर्वेषां पूजनं करणीयं देवाः द्विजाः गुरवः तेषां पूजनं करोति चेत् अनन्तरं शौचम् आर्जनम् आर्जवं ब्रह्मचर्यम् अहिंसा च एतत् सर्वं पालयति चेत् तस्य नाम एव शरीरं तप उच्यते शरीरतपः देवद्विजगुरुप्राज्ञपूजनम् इत्युक्ते किम् ईश्वरपूजा ईश्वरः ब्राह्मणः गुरुः ज्ञानी एतेषां सर्वेषां किं करणीयं पूजनं करणीयम् शौचम् इत्युक्ते शुद्धि पवित्रता भवेत् आर्जवं सरलता भवेत् जीवने सारल्यम् आवश्यकं ब्रह्मचर्यं ब्रह्मचर्याचरणम् इत्येव अर्थः अहिंसा च अहिंसा सहितं यत् करोति एतस्य नाम शारीरं शरीरसम्बन्धं तपः एतत् सर्वम् अनुष्ठानं करोति चेत् शरीरसम्बन्धमस्ति एतत् सर्वम् इति कारणेन शरीरतपः इति वदति शरीरेण कीदृशतपः करणीयः इत्येव अत्र उक्तवन्तः शरीरेण अस्माभिः तपसः आचरणं करणीयं तत् कथम् इति उक्तवन्तः पश्यतु अन्वयः देवद्विजगुरुप्राज्ञपूजनं शौचम् आर्जवं ब्रह्मचर्यं च अहिंसा शरीरं तप उच्यते किं किं शरीरेण करणीयम् इति उक्तवन्तः तात्पर्य ईश्वरः ब्राह्मणः गुरुः बुद्धिमान् इत्युक्ते ये ज्ञानिनः एतेषां पूजनं तदा किम् आवश्यकं शुद्धता सरलता ब्रह्मचर्यं तथा अहिंसापूर्वकं क्रियते तदा सः प्रवृत्ति शरीरस्य तपः इति कथ्यते स्पष्टमेकैककार्यं स्वीकृत्य कथं वदति इति पश्यतु अस्माभिः किं करणीयम् एतद् दृष्ट्वा तस्य अनुष्ठानं करणीयं तावदेव देवद्विजगुरुप्राज्ञपूजनं शौचमार्जवम् ब्रह्मचर्यमहिंसा च शारीरं तप उच्यते किं किमस्ति शारीरं तप देवाः द्विजाः गुरवः ज्ञानिनः एतेषां सर्वेषां पूजा करणीया अनन्तरं शुद्धि आचरणीयं शौचमाचरणीयम् आर्जवं सरलता आवश्यकी जीवने अवक्रता करणीया इत्युक्ते वक्र स्वभावः न भवेत् आर्जवम् इत्युक्ते शङ्करभाष्ये तदेव वदति अवक्रता साक्षात् स्वभावः भवेत् वक्र स्वभावः न भवेत् एतत् सर्वं ब्रह्मचर्यम् अहिंसा एतत् सर्वं शरीरेण एव करणीयं तस्मात् शारीरं शरीरप्रधान कारणम् इति कारणेन सर्वकार्यकरणेन सर्वमपि शरीरेण अस्माभिः करणीयमिति कारणेन एतस्य नाम किं शारीरिकतपः इति वदति एतस्य कारणं पञ्चकार्याणि एव इति अग्रिमश्लोकेषु भगवान् स्पष्टं करोति शरीरतपसः कथं शारीरिकं तपः भवति इति तस्य विवरणम् अग्रिमश्लोकेषु भवति अद्य वयम् अत्र समापयामः शरीरं भवति अनन्तरं मनसः अनन्तरं बुद्धिः एवम् एकैकस्य तपः किम् इति वदति ततोपि तदेकमेकं स्पष्टमपि करोति अद्य वयं पठितवन्तः प्रथमतया सात्विक आहाराः कथम् अस्माभिः आहारस्वीकरणं करणीयं सात्विक आहारः रजोगुणयुक्त आहारः तमोगुणयुक्त आहारः कीदृश आहारं वयं स्वीकुर्मः तादृशमेव अस्माकं स्वभावः भवति अनन्तरं सात्विकगुणत्यागः इत्युक्ते तपः अस्माभिः कथं यज्ञ अनुष्ठानं करणीयं सात्विकरीत्या कथं करणीयं राजसिकरीत्या कथं करणीयं तामसिकरीत्या कथं करणीयं नित्यजीवने एतस्य सर्वस्यापि
पालनम् अनुष्ठाने कथम् आनेतव्यं तदर्थम् एकमेकम् अस्माकं साक्षात् जीवने कथं वयम् अनुष्ठानं कर्तुं शक्नुमः तादृशरीत्या सरलीकृत्य जीवने प्रतिदिनम् अनुष्ठानयोग्यं भवेत् तादृशरीत्या आनयन् अस्ति। अद्य वयम् अत्र समापयामः। एतत् सर्वं जीवने आनेतुं वयं प्रयत्नं कुर्मः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शांति। अद्य धन्यवादः धन्यवादः गुरुजी। जी। हरि ओम पूर्णतया नमः श्रुतमेव किल? धन्यवादः। धन्यवादः, बहु उत्तममासीत्। धन्यवादः धन्यवादः। धन्यवादः। मिलामः धन्यवादः सर्वान् महोदय प्रणम्य। अष्टवादनपर्यन्तं न जी। अद्य 15 निमेषपूर्वं स्थगितम् किल? 5 श्लोकाः समाप्ताः किल? अधिकं चेत् पचनं न भवेत् अस्माकम्। एतत् सर्वं जीवने अनुष्ठाने आनेतव्यं खलु? आम् निश्चयेन महोदय। श्रूयते किम्? आमां श्रूयते श्रूयते। अहं सुरेन्द्रः महोदय। ओके। आहारविषये महोदय आम्। काञ्चन उदाहरणान् अपि वक्तुं शक्यते वा अत्र? आम्, रसयुक्तम् आहारम् इति उक्तम्। इत्युक्ते फलाहाराणि, सर्वफलेषु अपि रसं भवति किल? फलानि भवन्ति किल? सर्वफलानि अपि स्वीकृत्य पश्यन्तु, तद् रसयुक्तम् आहारं भवति। अनन्तरं स्निग्धता इत्युक्ते घृतम् अस्ति किल? हृदे सा स्निग्धता भवति, तैलस्य एकः स्वभावः। तादृश आहारः सात्विक आहाराः भवन्ति इति वदति। स्निग्धं भवेत्, अनन्तरं किं भवेत्? रसयुक्तं भवेत्। तादृश आहाराः किं किं भवति? अस्माकं सामान्यजीवने वयं स्वीकुर्मः घृतं, तस्य उत्तम उदाहरणमस्ति। नवनीतं तत्सर्वमपि अस्ति। अनन्तरं सर्वफलानि अपि रसयुक्त आहारः भवति। तदेव सात्विक आहारः। रजोगुणयुक्तम् इत्युक्ते स्पष्टमेव अस्ति। कटु अम्ल लवण कटु अथवा अम्ल लवण एतत् सर्वम् अधिकम् आवश्यकं। रुचिः भवति किल? टेस्ट् इति भवति किल? तस्य सर्वस्य अपि तद् रजोगुणयुक्त आहारः भवति। इत्युक्ते अधिकमरीचिकां स्थापयामः, अधिकलवणं स्थापयामः, अधिक अम्लं स्थापयामः, यत्किमपि भवतु, अथवा अधिकतिक्तं भवतु। रसानां सर्वविधरसानामपि एकः सामान्यं भवेत्। तदधिकं भवति चेत् तस्य नाम अस्ति रजोगुण आहारः, रजोगुणयुक्त आहारः। अनन्तरं तमोगुणयुक्तम् इत्युक्ते पुरातन आहारः। फ्रिड्ज् मध्ये स्थापयित्वा खादामः चेत् पुरातन आहारः। तद् एकयामं समाप्तम् इत्यर्थः। इत्युक्ते एकरात्रि 3 घण्टा अनन्तरं तद् भोजनं न करणीयम् इति वदति। एकयामं समाप्तं चेत् तत् पुरातनम् इति वदति। अनन्तरं किञ्चित् दुर्गन्धः आगच्छति चेत् तदपि न करणीयम्। तादृश आहारः, दुर्गन्धयुक्त आहारः, पुरातन आहारः, अनन्तरं किम्, एतत् सर्वमपि कीदृश आहारमस्ति? तमोगुणयुक्त आहारः इति वदति। तदनुसृतं किं भवति इति वदति? सत्त्वगुणयुक्त आहारसेवनेन अस्माकं गुणाः सत्त्वगुणाः भवन्ति। रजोगुणयुक्ताहारं स्वीकरोति चेत् रजोगुणः भवति, तमोगुणयुक्ताहारं स्वीकरोति चेत् तमोगुणं भवति। इदानीं तस्य गुणविषये उक्तवन्तः। इदानीं तस्य त्यागः अस्माभिः यज्ञकरणं कथं करणीयं तदेव। सत्त्वगुणम् इत्युक्ते शास्त्रविधिमनुसृत्य करणीयम् इति बुद्ध्या, इत्युक्ते एषः मम धर्मः इति
करोति चेत् दानं करोति मनुष्यः अहं मया अन्नदानं करणीयं तद् मम धर्मः सः इति विचिन्त्य करोति चेत् सात्विकदानम् इति वदति रजोगुणयुक्तदानम् इत्युक्ते किं स्वस्य नाम सर्वत्र प्रदर्शनं कृत्वा अहं ददामि इति भावेन अहङ्कारेण ददाति चेत् तत् कीदृशदानं भवति रजोगुणयुक्तं भवति तमोगुणयुक्तम् इत्युक्ते यत् न करणीयं तादृशदानं करोति किल तदेव तमोगुण यद् न दातव्यं तादृशवस्तूनि ददाति चेत् तमोगुणयुक्तदानम् इति वदति इतः परं तादृशप्रयत्नः कीदृशः करणीयः इति वदति तादृशतपः ब्रह्मचर्यम् एकैकं जीवने सात्विकगुणस्य आनयनं रजोगुणस्य त्यागः तमोगुणस्य त्यागः कीदृश आचारैः वयं कर्तुं शक्नुमः इति तपसः इति नाम्नि तपः इति नाम्नि तत्र वदति तदेव अद्य वयं दृष्टवन्तः आम् ओके महोदय धन्यवादः महोदय धन्यवादः तर्हि महोदय क्षम्यताम् अत्र तु अमेरिकादेशं तु सर्वमपि तमोगुणमेव अमेरिका न अमेरिका अस्ति अत्र क्षम्यतां केवलं अमेरिकायामपि तस्मिन्नेव दिने खादितुं शक्यते प्रातःकाले निर्माय एकयामं समाप्तं चेत् तमोगुणः भवति इति वदन्ति तत्र केवलं हास्योत्पादकम् एव उक्तवान् अहं क्षम्यतां महोदय बहवः धन्यवादाः धन्यवादाः महोदय